ಎಲ್ರಿಗೂ ನಮಸ್ಕಾರ. ಇವತ್ತು ಸೌಭಾಗ್ಯ ಮತ್ತು ಐಶ್ವರ್ಯವನ್ನು ಕೊಡುವ ಶುಕ್ರವಾರ. ಯಾಕಂದ್ರೆ ಇವತ್ತು ಸೌಭಾಗ್ಯ ಯೋಗ ಶುಕ್ರವಾರದ ದಿನ ಬಂದಿದೆ. ಹಾಗಾಗಿ ಇವತ್ತು ನಾನು ಎಲ್ಲೂ ಸಿಗದ ಒಂದು ಅತ್ಯಂತ ಶಕ್ತಿಶಾಲಿ ಶ್ರೀಲಕ್ಷ್ಮಿ ತಾಯಿಯ ಮಂತ್ರವನ್ನು ಜಪಿಸ್ತಿದ್ದೇನೆ. ಈ ಮಂತ್ರದ ಹೆಸರು ಐಶ್ವರ್ಯ ಲಕ್ಷ್ಮಿ ಮಂತ್ರ. ಈ ಮಂತ್ರವನ್ನು ಇವತ್ತು ಭಕ್ತಿಯಿಂದ ಪೂರ್ತಿ 108 ಬಾರಿ ಕೇಳಿದ್ರೆ ಅಥವಾ ಜಪಿಸಿದ್ರೆ ಅಖಂಡ ಸೌಭಾಗ್ಯ ಪ್ರಾಪ್ತಿಯಾಗ್ತದೆ, ಅಷ್ಟೈಶ್ವರ್ಯ ದೊರೆಯುತ್ತದೆ, ಯಶಸ್ಸು ಮತ್ತು ಕೀರ್ತಿ ಲಭಿಸುತ್ತದೆ, ಧನ ಸಂಪತ್ತು ಪ್ರಾಪ್ತಿಯಾಗುತ್ತದೆ, ದುಃಖ ದೂರವಾಗುತ್ತದೆ ಮತ್ತು ಶ್ರೀಲಕ್ಷ್ಮಿ ತಾಯಿಯ ಜೊತೆ ನಾರಾಯಣ ದೇವರ ಕೃಪೆಯೂ ಪ್ರಾಪ್ತಿಯಾಗುತ್ತದೆ. ನಿನ್ನೆ ನಾನು ಕೇಳಿದ ಪ್ರಶ್ನೆ, ಗುರು ಬೃಹಸ್ಪತಿಗಳ ಪತ್ನಿಯ ಹೆಸರೇನು ಎಂದು. ಈ ಪ್ರಶ್ನೆಗೆ ಸರಿಯುತ್ತರ ಬಿ ತಾರಾದೇವಿ. ಸರಿಯುತ್ತರ ಕೊಟ್ಟವರಲ್ಲಿ ಒಬ್ಬರ ಹೆಸರು ಮಂಜುಳಾ ಎಸ್. ಮಂಜುಳಾ ಅವರೇ, ಭಕ್ತಿ ಮಾಡುವುದನ್ನು ಬಿಡ್ಬೇಡಿ ಅಂತ ಹೇಳ್ತಾ ಇವತ್ತಿನ ಪ್ರಶ್ನೆಯನ್ನು ನೋಡುವ. ಶ್ರೀಲಕ್ಷ್ಮಿ ತಾಯಿ ಎಲ್ಲಿಂದ ಉದ್ಭವಿಸಿದರು? ಎ ಭೂಲೋಕ, ಬಿ ಅಮೃತ ಕಲಶ, ಸಿ ಕ್ಷೀರಸಾಗರ, ಡಿ ಕಲ್ಪವೃಕ್ಷ. ಈ ಪ್ರಶ್ನೆಗೆ ಸರಿಯುತ್ತರ ಕೊಟ್ಟವರಲ್ಲಿ ಒಬ್ಬರ ಹೆಸರನ್ನು ನಾಳಿನ ವಿಡಿಯೋದಲ್ಲಿ ಹೇಳ್ತೇನೆ. ಬನ್ನಿ, ಈಗ ಈ ಶಕ್ತಿಶಾಲಿ ಐಶ್ವರ್ಯ ಲಕ್ಷ್ಮಿ ಮಂತ್ರವನ್ನು 108 ಬಾರಿ ಭಕ್ತಿಯಿಂದ ಕೇಳುವ. ಅದಕ್ಕಿಂತ ಮುಂಚೆ ಜೈ ಐಶ್ವರ್ಯ ಲಕ್ಷ್ಮಿ ಮಾತೆ ಎಂದು ಕಮೆಂಟ್ ಮಾಡಿ. ಚಾನಲಿಗೆ ಹೊಸಬ್ರಾಗಿದ್ರೆ ಚಾನಲನ್ನು ಸಬ್ಸ್ಕ್ರೈಬ್ ಮಾಡಿ, ಹತ್ರ ಇರುವ ಬೆಲ್ ಬಟನ್ ಪ್ರೆಸ್ ಮಾಡಿ, ಆಲ್ ಅನ್ನುವ ಆಪ್ಷನ್ ಅನ್ನು ಸೆಲೆಕ್ಟ್ ಮಾಡಿ. ನಮಾಮಿ ಸರ್ವಲೋಕಾನಾಂ ಜನನೀಮಬ್ಧಿಸಂಭವಾಂ ಶ್ರಿಯಂ ನಿದ್ರಾ ಪದ್ಮಾಕ್ಷಿ ವಿಷ್ಣುವಕ್ಷಸ್ಥಲಸ್ಥಿತಾಂ. ಓಂ ಶ್ರೀ ಐಶ್ವರ್ಯಲಕ್ಷ್ಮಿಯೇ ನಮಃ. ನಮಾಮಿ ಸರ್ವಲೋಕಾನಾಂ ಜನನೀಮಬ್ಧಿಸಂಭವಾಂ ಶ್ರಿಯಂ ನಿದ್ರಾ ಪದ್ಮಾಕ್ಷಿ ವಿಷ್ಣುವಕ್ಷಸ್ಥಲಸ್ಥಿತಾಂ. ಓಂ ಶ್ರೀ ಐಶ್ವರ್ಯಲಕ್ಷ್ಮಿಯೇ ನಮಃ. ನಮಾಮಿ ಸರ್ವಲೋಕಾನಾಂ ಜನನೀಮಬ್ಧಿಸಂಭವಾಂ ಶ್ರಿಯಂ ನಿದ್ರಾ ಪದ್ಮಾಕ್ಷಿ ವಿಷ್ಣುವಕ್ಷಸ್ಥಲಸ್ಥಿತಾಂ. ಓಂ ಶ್ರೀ ಐಶ್ವರ್ಯಲಕ್ಷ್ಮಿಯೇ ನಮಃ. ನಮಾಮಿ ಸರ್ವಲೋಕಾನಾಂ ಜನನೀಮಬ್ಧಿಸಂಭವಾಂ ಶ್ರಿಯಂ ನಿದ್ರಾ ಪದ್ಮಾಕ್ಷಿ ವಿಷ್ಣುವಕ್ಷಸ್ಥಲಸ್ಥಿತಾಂ. ಓಂ ಶ್ರೀ ಐಶ್ವರ್ಯಲಕ್ಷ್ಮಿಯೇ ನಮಃ. ನಮಾಮಿ ಸರ್ವಲೋಕಾನಾಂ ಜನನೀಮಬ್ಧಿಸಂಭವಾಂ ಶ್ರಿಯಂ ನಿದ್ರಾ ಪದ್ಮಾಕ್ಷಿ ವಿಷ್ಣುವಕ್ಷಸ್ಥಲಸ್ಥಿತಾಂ. ಓಂ ಶ್ರೀ ಐಶ್ವರ್ಯಲಕ್ಷ್ಮಿಯೇ ನಮಃ. ನಮಾಮಿ ಸರ್ವಲೋಕಾನಾಂ ಜನನೀಮಬ್ಧಿಸಂಭವಾಂ ಶ್ರಿಯಂ ನಿದ್ರಾ ಪದ್ಮಾಕ್ಷಿ ವಿಷ್ಣುವಕ್ಷಸ್ಥಲಸ್ಥಿತಾಂ. ಓಂ ಶ್ರೀ ಐಶ್ವರ್ಯಲಕ್ಷ್ಮಿಯೇ ನಮಃ. ನಮಾಮಿ ಸರ್ವಲೋಕಾನಾಂ ಜನನೀಮಬ್ಧಿಸಂಭವಾಂ ಶ್ರಿಯಂ ನಿದ್ರಾ ಪದ್ಮಾಕ್ಷಿ ವಿಷ್ಣುವಕ್ಷಸ್ಥಲಸ್ಥಿತಾಂ. ಓಂ ಶ್ರೀ ಐಶ್ವರ್ಯಲಕ್ಷ್ಮಿಯೇ ನಮಃ. ನಮಾಮಿ ಸರ್ವಲೋಕಾನಾಂ ಜನನೀಮಬ್ಧಿಸಂಭವಾಂ ಶ್ರಿಯಂ ನಿದ್ರಾ ಪದ್ಮಾಕ್ಷಿ ವಿಷ್ಣುವಕ್ಷಸ್ಥಲಸ್ಥಿತಾಂ. ಓಂ ಶ್ರೀ ಐಶ್ವರ್ಯಲಕ್ಷ್ಮಿಯೇ ನಮಃ. ನಮಾಮಿ ಸರ್ವಲೋಕಾನಾಂ ಜನನೀಮಬ್ಧಿಸಂಭವಾಂ ಶ್ರಿಯಂ ನಿದ್ರಾ ಪದ್ಮಾಕ್ಷಿ ವಿಷ್ಣುವಕ್ಷಸ್ಥಲಸ್ಥಿತಾಂ. ಓಂ ಶ್ರೀ ಐಶ್ವರ್ಯಲಕ್ಷ್ಮಿಯೇ ನಮಃ. ನಮಾಮಿ ಸರ್ವಲೋಕಾನಾಂ ಜನನೀಮಬ್ಧಿಸಂಭವಾಂ ಶ್ರಿಯಂ ನಿದ್ರಾ ಪದ್ಮಾಕ್ಷಿ ವಿಷ್ಣುವಕ್ಷಸ್ಥಲಸ್ಥಿತಾಂ. ಓಂ ಶ್ರೀ ಐಶ್ವರ್ಯಲಕ್ಷ್ಮಿಯೇ ನಮಃ. नमामि सर्वलोकानां जननीमब्धिसम्भवां श्रियं निद्रा पद्माक्षी विष्णुवक्षस्थलस्थिताम्। ॐ श्री ऐश्वर्यलक्ष्मीये नमः। नमामि सर्वलोकानां जननीमब्धिसम्भवां श्रियं निद्रा पद्माक्षी विष्णुवक्षस्थलस्थिताम्। ॐ श्री ऐश्वर्यलक्ष्मीये नमः। नमामि सर्वलोकानां जननीमब्धिसम्भवां श्रियं निद्रा पद्माक्षी विष्णुवक्षस्थलस्थिताम्। ॐ श्री ऐश्वर्यलक्ष्मीये नमः। नमामि सर्वलोकानां जननीमब्धिसम्भवां श्रियं निद्रा पद्माक्षी विष्णुवक्षस्थलस्थिताम्। ॐ श्री ऐश्वर्यलक्ष्मीये नमः। नमामि सर्वलोकानां जननीमब्धिसम्भवां श्रियं निद्रा पद्माक्षी विष्णुवक्षस्थलस्थिताम्। ॐ श्री ऐश्वर्यलक्ष्मीये नमः। नमामि सर्वलोकानां जननीमब्धिसम्भवां श्रियं निद्रा पद्माक्षी विष्णुवक्षस्थलस्थिताम्। ॐ श्री ऐश्वर्यलक्ष्मीये नमः। नमामि सर्वलोकानां जननीमब्धिसम्भवां श्रियं निद्रा पद्माक्षी विष्णुवक्षस्थलस्थिताम्। ॐ श्री ऐश्वर्यलक्ष्मीये नमः। नमामि सर्वलोकानां जननीमब्धिसम्भवां श्रियं निद्रा पद्माक्षी विष्णुवक्षस्थलस्थिताम्। ॐ श्री ऐश्वर्यलक्ष्मीये नमः। नमामि सर्वलोकानां जननीमब्धिसम्भवां श्रियं निद्रा पद्माक्षी विष्णुवक्षस्थलस्थिताम्। ॐ श्री ऐश्वर्यलक्ष्मीये नमः। नमामि सर्वलोकानां जननीमब्धिसम्भवां श्रियं निद्रा पद्माक्षी विष्णुवक्षस्थलस्थिताम्। ॐ श्री ऐश्वर्यलक्ष्मीये नमः। नमामि सर्वलोकानां जननीमब्धिसम्भवां श्रियं निद्रा पद्माक्षी विष्णुवक्षस्थलस्थिताम्। ॐ श्री ऐश्वर्यलक्ष्मीये नमः। नमामि सर्वलोकानां जननीमब्धिसम्भवां श्रियं निद्रा पद्माक्षी विष्णुवक्षस्थलस्थिताम्। ॐ श्री ऐश्वर्यलक्ष्मीये नमः। नमामि सर्वलोकानां जननीमब्धिसम्भवां श्रियं निद्रा पद्माक्षी विष्णुवक्षस्थलस्थिताम्। ॐ श्री ऐश्वर्यलक्ष्मीये नमः। नमामि सर्वलोकानां जननीमब्धिसम्भवां श्रियं निद्रा पद्माक्षी विष्णुवक्षस्थलस्थिताम्। ॐ श्री ऐश्वर्यलक्ष्मीये नमः। नमामि सर्वलोकानां जननीमब्धिसम्भवां श्रियं निद्रा पद्माक्षी विष्णुवक्षस्थलस्थिताम्। ॐ श्री ऐश्वर्यलक्ष्मीये नमः। नमामि सर्वलोकानां जननीमब्धिसम्भवां श्रियं निद्रा पद्माक्षी विष्णुवक्षस्थलस्थिताम्। ॐ श्री ऐश्वर्यलक्ष्मीये नमः। नमामि सर्वलोकानां जननीमब्धिसम्भवां। श्रियं निद्रा पद्माक्षी विष्णुवक्षस्थलस्थिताम्। ॐ श्री ऐश्वर्यलक्ष्मीये नमः। नमामि सर्वलोकानां जननीमब्धिसम्भवां श्रियं निद्रा पद्माक्षी विष्णुवक्षस्थलस्थिताम्। ॐ श्री ऐश्वर्यलक्ष्मीये नमः। नमामि सर्वलोकानां जननीमब्धिसम्भवां श्रियं निद्रा पद्माक्षी विष्णुवक्षस्थलस्थिताम्। ॐ श्री ऐश्वर्यलक्ष्मीये नमः। नमामि सर्वलोकानां जननीमब्धिसम्भवां श्रियं निद्रा पद्माक्षी विष्णुवक्षस्थलस्थिताम्। ॐ श्री ऐश्वर्यलक्ष्मीये नमः। नमामि सर्वलोकानां जननीमब्धिसम्भवां श्रियं निद्रा पद्माक्षी विष्णुवक्षस्थलस्थिताम्। ॐ श्री ऐश्वर्यलक्ष्मीये नमः। नमामि सर्वलोकानां जननीमब्धिसम्भवां श्रियं निद्रा पद्माक्षी विष्णुवक्षस्थलस्थिताम्। ॐ श्री ऐश्वर्यलक्ष्मीये नमः। नमामि सर्वलोकानां जननीमब्धिसम्भवां श्रियं निद्रा पद्माक्षी विष्णुवक्षस्थलस्थिताम्। ॐ श्री ऐश्वर्यलक्ष्मीये नमः। नमामि सर्वलोकानां जननीमब्धिसम्भवां श्रियं निद्रा पद्माक्षी विष्णुवक्षस्थलस्थिताम्। ॐ श्री ऐश्वर्यलक्ष्मीये नमः। नमामि सर्वलोकानां जननीमब्धिसम्भवां श्रियं निद्रा पद्माक्षी विष्णुवक्षस्थलस्थिताम्। ॐ श्री ऐश्वर्यलक्ष्मीये नमः। नमामि सर्वलोकानां जननीमब्धिसम्भवां श्रियं निद्रा पद्माक्षी विष्णुवक्षस्थलस्थिताम्। ॐ श्री ऐश्वर्यलक्ष्मीये नमः। नमामि सर्वलोकानां जननीमब्धिसम्भवां श्रियं निद्रा पद्माक्षी विष्णुवक्षस्थलस्थिताम्। ॐ श्री ऐश्वर्यलक्ष्मीये नमः। नमामि सर्वलोकानां जननीमब्धिसम्भवां श्रियं निद्रा पद्माक्षी विष्णुवक्षस्थलस्थिताम्। ॐ श्री ऐश्वर्यलक्ष्मीये नमः। नमामि सर्वलोकानां जननीमब्धिसम्भवां श्रियं निद्रा पद्माक्षी विष्णुवक्षस्थलस्थिताम्। ॐ श्री ऐश्वर्यलक्ष्मीये नमः। नमामि सर्वलोकानां जननीमब्धिसम्भवां श्रियं निद्रा पद्माक्षी विष्णुवक्षस्थलस्थिताम्। ॐ श्री ऐश्वर्यलक्ष्मीये नमः। नमामि सर्वलोकानां जननीमब्धिसम्भवां श्रियं निद्रा पद्माक्षी विष्णुवक्षस्थलस्थिताम्। ॐ श्री ऐश्वर्यलक्ष्मीये नमः। नमामि सर्वलोकानां जननीमब्धिसम्भवां श्रियं निद्रा पद्माक्षी विष्णुवक्षस्थलस्थिताम्। ॐ श्री ऐश्वर्यलक्ष्मीये नमः। नमामि सर्वलोकानां जननीमब्धिसम्भवां श्रियं निद्रा पद्माक्षी विष्णुवक्षस्थलस्थिताम्। ॐ श्री ऐश्वर्यलक्ष्मीये नमः। नमामि सर्वलोकानां जननीमब्धिसम्भवां श्रियं निद्रा पद्माक्षी विष्णुवक्षस्थलस्थिताम्। ॐ श्री ऐश्वर्यलक्ष्मीये नमः। नमामि सर्वलोकानां जननीमब्धिसम्भवां श्रियं निद्रा पद्माक्षी विष्णुवक्षस्थलस्थिताम्। ॐ श्री ऐश्वर्यलक्ष्मीये नमः। नमामि सर्वलोकानां जननीमब्धिसम्भवां श्रियं निद्रा पद्माक्षी विष्णुवक्षस्थलस्थिताम्। ॐ श्री ऐश्वर्यलक्ष्मीये नमः। नमामि सर्वलोकानां जननीमब्धिसम्भवां श्रियं निद्रा पद्माक्षी विष्णुवक्षस्थलस्थिताम्। ॐ श्री ऐश्वर्यलक्ष्मीये नमः। नमामि सर्वलोकानां जननीमब्धिसम्भवां श्रियं निद्रा पद्माक्षी विष्णुवक्षस्थलस्थिताम्। ॐ श्री ऐश्वर्यलक्ष्मीये नमः। नमामि सर्वलोकानां जननीमब्धिसम्भवां श्रियं निद्रा पद्माक्षी विष्णुवक्षस्थलस्थिताम्। ॐ श्री ऐश्वर्यलक्ष्मीये नमः। नमामि सर्वलोकानां जननीमब्धिसम्भवां श्रियं निद्रा पद्माक्षी विष्णुवक्षस्थलस्थिताम्। ॐ श्री ऐश्वर्यलक्ष्मीये नमः। नमामि सर्वलोकानां जननीमब्धिसम्भवां श्रियं निद्रा पद्माक्षी विष्णुवक्षस्थलस्थिताम्। ॐ श्री ऐश्वर्यलक्ष्मीये नमः। नमामि सर्वलोकानां जननीमब्धिसम्भवां श्रियं निद्रा पद्माक्षी विष्णुवक्षस्थलस्थिताम्। ॐ श्री ऐश्वर्यलक्ष्मीये नमः। नमामि सर्वलोकानां जननीमब्धिसम्भवां श्रियं निद्रा पद्माक्षी विष्णुवक्षस्थलस्थिताम्। ॐ श्री ऐश्वर्यलक्ष्मीये नमः। नमामि सर्वलोकानां जननीमब्धिसम्भवां श्रियं निद्रा पद्माक्षी विष्णुवक्षस्थलस्थिताम्। ॐ श्री ऐश्वर्यलक्ष्मीये नमः। नमामि सर्वलोकानां जननीमब्धिसम्भवां श्रियं निद्रा पद्माक्षी विष्णुवक्षस्थलस्थिताम्। ॐ श्री ऐश्वर्यलक्ष्मीये नमः। नमामि सर्वलोकानां जननीमब्धिसम्भवां श्रियं निद्रा पद्माक्षी विष्णुवक्षस्थलस्थिताम्। ॐ श्री ऐश्वर्यलक्ष्मीये नमः। नमामि सर्वलोकानां जननीमब्धिसम्भवां श्रियं निद्रा पद्माक्षी विष्णुवक्षस्थलस्थिताम्। ॐ श्री ऐश्वर्यलक्ष्मीये नमः। नमामि सर्वलोकानां जननीमब्धिसम्भवां श्रियं निद्रा पद्माक्षी विष्णुवक्षस्थलस्थिताम्। ॐ श्री ऐश्वर्यलक्ष्मीये नमः। नमामि सर्वलोकानां जननीमब्धिसम्भवां श्रियं निद्रा पद्माक्षी विष्णुवक्षस्थलस्थिताम्। ॐ श्री ऐश्वर्यलक्ष्मीये नमः। नमामि सर्वलोकानां जननीमब्धिसम्भवां। श्रियं निद्रा पद्माक्षी विष्णुवक्षस्थलस्थिताम्। ॐ श्री ऐश्वर्यलक्ष्मीये नमः। नमामि सर्वलोकानां जननीमब्धिसम्भवां श्रियं निद्रा पद्माक्षी विष्णुवक्षस्थलस्थिताम्। ॐ श्री ऐश्वर्यलक्ष्मीये नमः। नमामि सर्वलोकानां जननीमब्धिसम्भवां श्रियं निद्रा पद्माक्षी विष्णुवक्षस्थलस्थिताम्। ॐ श्री ऐश्वर्यलक्ष्मीये नमः। नमामि सर्वलोकानां जननीमब्धिसम्भवां श्रियं निद्रा पद्माक्षी विष्णुवक्षस्थलस्थिताम्। ॐ श्री ऐश्वर्यलक्ष्मीये नमः। नमामि सर्वलोकानां जननीमब्धिसम्भवां श्रियं निद्रा पद्माक्षी विष्णुवक्षस्थलस्थिताम्। ॐ श्री ऐश्वर्यलक्ष्मीये नमः। नमामि सर्वलोकानां जननीमब्धिसम्भवां श्रियं निद्रा पद्माक्षी विष्णुवक्षस्थलस्थिताम्। ॐ श्री ऐश्वर्यलक्ष्मीये नमः। नमामि सर्वलोकानां जननीमब्धिसम्भवां श्रियं निद्रा पद्माक्षी विष्णुवक्षस्थलस्थिताम्। ॐ श्री ऐश्वर्यलक्ष्मीये नमः। नमामि सर्वलोकानां जननीमब्धिसम्भवां श्रियं निद्रा पद्माक्षी विष्णुवक्षस्थलस्थिताम्। ॐ श्री ऐश्वर्यलक्ष्मीये नमः। नमामि सर्वलोकानां जननीमब्धिसम्भवां श्रियं निद्रा पद्माक्षी विष्णुवक्षस्थलस्थिताम्। ॐ श्री ऐश्वर्यलक्ष्मीये नमः। नमामि सर्वलोकानां जननीमब्धिसम्भवां श्रियं निद्रा पद्माक्षी विष्णुवक्षस्थलस्थिताम्। ॐ श्री ऐश्वर्यलक्ष्मीये नमः। नमामि सर्वलोकानां जननीमब्धिसम्भवां श्रियं निद्रा पद्माक्षी विष्णुवक्षस्थलस्थिताम्। ॐ श्री ऐश्वर्यलक्ष्मीये नमः। नमामि सर्वलोकानां जननीमब्धिसम्भवां श्रियं निद्रा पद्माक्षी विष्णुवक्षस्थलस्थिताम्। ॐ श्री ऐश्वर्यलक्ष्मीये नमः। नमामि सर्वलोकानां जननीमब्धिसम्भवां श्रियं निद्रा पद्माक्षी विष्णुवक्षस्थलस्थिताम्। ॐ श्री ऐश्वर्यलक्ष्मीये नमः। नमामि सर्वलोकानां जननीमब्धिसम्भवां श्रियं निद्रा पद्माक्षी विष्णुवक्षस्थलस्थिताम्। ॐ श्री ऐश्वर्यलक्ष्मीये नमः। नमामि सर्वलोकानां जननीमब्धिसम्भवां श्रियं निद्रा पद्माक्षी विष्णुवक्षस्थलस्थिताम्। ॐ श्री ऐश्वर्यलक्ष्मीये नमः। नमामि सर्वलोकानां जननीमब्धिसम्भवां श्रियं निद्रा पद्माक्षी विष्णुवक्षस्थलस्थिताम्। ॐ श्री ऐश्वर्यलक्ष्मीये नमः। नमामि सर्वलोकानां जननीमब्धिसम्भवां श्रियं निद्रा पद्माक्षी विष्णुवक्षस्थलस्थिताम्। ॐ श्री ऐश्वर्यलक्ष्मीये नमः। नमामि सर्वलोकानां जननीमब्धिसम्भवां श्रियं निद्रा पद्माक्षी विष्णुवक्षस्थलस्थिताम्। ॐ श्री ऐश्वर्यलक्ष्मीये नमः। नमामि सर्वलोकानां जननीमब्धिसम्भवां श्रियं निद्रा पद्माक्षी विष्णुवक्षस्थलस्थिताम्। ॐ श्री ऐश्वर्यलक्ष्मीये नमः। नमामि सर्वलोकानां जननीमब्धिसम्भवां श्रियं निद्रा पद्माक्षी विष्णुवक्षस्थलस्थिताम्। ॐ श्री ऐश्वर्यलक्ष्मीये नमः। नमामि सर्वलोकानां जननीमब्धिसम्भवां श्रियं निद्रा पद्माक्षी विष्णुवक्षस्थलस्थिताम्। ॐ श्री ऐश्वर्यलक्ष्मीये नमः। नमामि सर्वलोकानां जननीमब्धिसम्भवां श्रियं निद्रा पद्माक्षी विष्णुवक्षस्थलस्थिताम्। ॐ श्री ऐश्वर्यलक्ष्मीये नमः। नमामि सर्वलोकानां जननीमब्धिसम्भवां श्रियं निद्रा पद्माक्षी विष्णुवक्षस्थलस्थिताम्। ॐ श्री ऐश्वर्यलक्ष्मीये नमः। नमामि सर्वलोकानां जननीमब्धिसम्भवां श्रियं निद्रा पद्माक्षी विष्णुवक्षस्थलस्थिताम्। ॐ श्री ऐश्वर्यलक्ष्मीये नमः। नमामि सर्वलोकानां जननीमब्धिसम्भवां श्रियं निद्रा पद्माक्षी विष्णुवक्षस्थलस्थिताम्। ॐ श्री ऐश्वर्यलक्ष्मीये नमः। नमामि सर्वलोकानां जननीमब्धिसम्भवां श्रियं निद्रा पद्माक्षी विष्णुवक्षस्थलस्थिताम्। ॐ श्री ऐश्वर्यलक्ष्मीये नमः। नमामि सर्वलोकानां जननीमब्धिसम्भवां श्रियं निद्रा पद्माक्षी विष्णुवक्षस्थलस्थिताम्। ॐ श्री ऐश्वर्यलक्ष्मीये नमः। नमामि सर्वलोकानां जननीमब्धिसम्भवां श्रियं निद्रा पद्माक्षी विष्णुवक्षस्थलस्थिताम्। ॐ श्री ऐश्वर्यलक्ष्मीये नमः। नमामि सर्वलोकानां जननीमब्धिसम्भवां श्रियं निद्रा पद्माक्षी विष्णुवक्षस्थलस्थिताम्। ॐ श्री ऐश्वर्यलक्ष्मीये नमः। नमामि सर्वलोकानां जननीमब्धिसम्भवां श्रियं निद्रा पद्माक्षी विष्णुवक्षस्थलस्थिताम्। ॐ श्री ऐश्वर्यलक्ष्मीये नमः। नमामि सर्वलोकानां जननीमब्धिसम्भवां श्रियं निद्रा पद्माक्षी विष्णुवक्षस्थलस्थिताम्। ॐ श्री ऐश्वर्यलक्ष्मीये नमः। नमामि सर्वलोकानां जननीमब्धिसम्भवां श्रियं निद्रा पद्माक्षी विष्णुवक्षस्थलस्थिताम्। ॐ श्री ऐश्वर्यलक्ष्मीये नमः। नमामि सर्वलोकानां जननीमब्धिसम्भवां श्रियं निद्रा पद्माक्षी विष्णुवक्षस्थलस्थिताम्। ॐ श्री ऐश्वर्यलक्ष्मीये नमः। नमामि सर्वलोकानां जननीमब्धिसम्भवां। श्रियं निद्रा पद्माक्षी विष्णुवक्षस्थलस्थिता। ॐ श्री ऐश्वर्यलक्ष्मीये नमः। नमामि सर्वलोकानां जननीमब्धिसम्भवां श्रियं निद्रा पद्माक्षी विष्णुवक्षस्थलस्थितां। ॐ श्री ऐश्वर्यलक्ष्मीये नमः। नमामि सर्वलोकानां जननीमब्धिसम्भवां श्रियं निद्रा पद्माक्षी विष्णुवक्षस्थलस्थितां। ॐ श्री ऐश्वर्यलक्ष्मीये नमः। नमामि सर्वलोकानां जननीमब्धिसम्भवां श्रियं निद्रा पद्माक्षी विष्णुवक्षस्थलस्थितां। ॐ श्री ऐश्वर्यलक्ष्मीये नमः। नमामि सर्वलोकानां जननीमब्धिसम्भवां श्रियं निद्रा पद्माक्षी विष्णुवक्षस्थलस्थितां। ॐ श्री ऐश्वर्यलक्ष्मीये नमः। नमामि सर्वलोकानां जननीमब्धिसम्भवां श्रियं निद्रा पद्माक्षी विष्णुवक्षस्थलस्थितां। ॐ श्री ऐश्वर्यलक्ष्मीये नमः। नमामि सर्वलोकानां जननीमब्धिसम्भवां श्रियं निद्रा पद्माक्षी विष्णुवक्षस्थलस्थितां। ॐ श्री ऐश्वर्यलक्ष्मीये नमः। नमामि सर्वलोकानां जननीमब्धिसम्भवां श्रियं निद्रा पद्माक्षी विष्णुवक्षस्थलस्थितां। ॐ श्री ऐश्वर्यलक्ष्मीये नमः। नमामि सर्वलोकानां जननीमब्धिसम्भवां श्रियं निद्रा पद्माक्षी विष्णुवक्षस्थलस्थितां। ॐ श्री ऐश्वर्यलक्ष्मीये नमः। नमामि सर्वलोकानां जननीमब्धिसम्भवां श्रियं निद्रा पद्माक्षी विष्णुवक्षस्थलस्थितां। ॐ श्री ऐश्वर्यलक्ष्मीये नमः। नमामि सर्वलोकानां जननीमब्धिसम्भवां श्रियं निद्रा पद्माक्षी विष्णुवक्षस्थलस्थितां। ॐ श्री ऐश्वर्यलक्ष्मीये नमः। नमामि सर्वलोकानां जननीमब्धिसम्भवां श्रियं निद्रा पद्माक्षी विष्णुवक्षस्थलस्थितां। ॐ श्री ऐश्वर्यलक्ष्मीये नमः। नमामि सर्वलोकानां जननीमब्धिसम्भवां श्रियं निद्रा पद्माक्षी विष्णुवक्षस्थलस्थितां। ॐ श्री ऐश्वर्यलक्ष्मीये नमः। नमामि सर्वलोकानां जननीमब्धिसम्भवां श्रियं निद्रा पद्माक्षी विष्णुवक्षस्थलस्थितां। ॐ श्री ऐश्वर्यलक्ष्मीये नमः। नमामि सर्वलोकानां जननीमब्धिसम्भवां श्रियं निद्रा पद्माक्षी विष्णुवक्षस्थलस्थितां। ॐ श्री ऐश्वर्यलक्ष्मीये नमः। नमामि सर्वलोकानां जननीमब्धिसम्भवां श्रियं निद्रा पद्माक्षी विष्णुवक्षस्थलस्थितां। ॐ श्री ऐश्वर्यलक्ष्मीये नमः।